श्रीगीतामाहात्म्यं धरो उवाच भगवन् परमेशाना भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। विष्णुरुवाच प्रारब्धं भुज्यमानोऽपि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्बसा। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धवपार्षदैः सहायो जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयोऽहं तिष्ठामि गीता मे चोत्तमं गृहं। गीताज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। अर्धमात्राक्षरा नित्या स्वनिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनं। वेदत्रयी परानन्दा तत्त्वार्थज्ञानमञ्जसा योऽष्टादश जपे नित्यं नरो निश्चलमानसः। ज्ञानसिद्धिं स लभते ततो याति परं पदं। पाठे समर्थः सम्पूर्णे तदर्थं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत्। षडंसं जपमानस्तु सोमयागफलं लभेत्। एकाध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेत् चिरम्। अध्यायश्लोकपादं वा नित्यं यः पठेत् नरः स याति नरतां यावत् मनुकालं वसुन्धरे। गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीणेकं तदर्थं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं। गीतापाठसमायुक्तो मृतो मानुषतां व्रजेत्। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां। गीतेत्युच्चरसंयुक्तो म्रियमाणो गतिं लभेत्। गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं संवाप्नोति विष्णुना सह मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः। जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदं। गीतामाश्रित्य बहवो भूभुजो जनकादयः निर्धूतकल्मषा लोके गीतायातः परं पदम्। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य समयेव युदाहृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। सूत उवाच माहात्म्यमेतद्गीताया मया प्रोक्तं सनातनं। गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। एकं सहस्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव। एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा। वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययम्।